श्रीकृष्णपरब्रह्मणे नमः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ अष्टमोऽध्यायः अथ अष्टमोऽध्यायः अक्षरपरब्रह्मयोगः अक्षरपरब्रह्मयोगः अर्जुन उवाच अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं तद् ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते ैवम् किमुच्यते अधियज्ञः कथं कोत्रा अधियज्ञः कथं कोत्रा देहेस्मिन् मधुसूदन देहेस्मिन् मधुसूदन प्रयाणकाले च कथम् ले च कथम् ज्ञेयोसि नियतात्मभिः ज्ञेयोसि नियतात्मभिः श्रीभगवानुवाच श्रीभगवानुवाच अक्षरम् ब्रह्म परमम् ब्रह्म स्वभावोध्यात्ममुच्यते स्वभावोध्यात्ममुच्यते भूतभावोद्भवकरः भूतभावोद्भवकरः विसर्गः कर्मसङ्गितः विसर्गः कर्म सन्नितः अधिभूतं क्षरो भावः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र अदि यज्ञोहमे देहे देहभृतां वर देहे देहभृतां वर अंतकाले च मामेव अंतकाले च मामेव स्मरन्मुक्त्वा कलेवरम् स्मरन्मुक्त्वा कलेभरम् यः प्रयाति समद्भावम् यः प्रयाति समद्भावम् याति नास्त्यत्र संशयः याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावम् यम्यम वापि स्मरण भावम् यजत्यन्ते काले भरम् तदत्यन्ते काले भरम् तं तमेवैति कौन्तेय तं तमेवैति कौन्तेय सदा तद्भावभावितः सदा तद्भाव तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मामनुस्मरयुध्य च मय्यर्पितमनोबुद्धिः मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः मामे वैश्यस्य अभ्यासयोगयुक्तेन अभ्यासयोगयुक्तेन चेतसा

कविं पुराणमनुशासितारम् अणोरणीयां स मनुस्मरेद्यः अणोरणीयां सर्वस्य धातारमचिन्त्यरूपम् सर्वस्य दातारमचिन्त्यरूपम्

भक्त्या योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतम् परं पुरुषमुपैति दिव्यम् सतं परं पुरुषमुपैति दिव्यम् यद

यदिच्छन्तो ब्रह्मचर्यम् चरन्ति प्रवक्ष्ये तत्ते सर्वद्वाराणि संयम्या सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मनोहृदि निरुध्य च मूर्ध्धायात्मनः प्राणम् प्राणम् आस्तितो योगधारणाम् आस्तितो योगधारणाम् ओमित्येकाक्षरं ब्रह्मा मित्येकाक्षरम् ब्रह्म व्याहरन्मामनुस्मरन् व्याहरन्मामनुस्मरन् यः प्रयाति त्यजन्देहम् यः प्रयाति त्यजन् देहम् स याति परमा

नित्ययुक्तस्य योगिनः नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोर्जुना तु कौन्तेयतु कौन्तेय पुनर्जन्म न विद्यते पुनर्जन्मन विद्यते सहस्रयुगपर्यन्तम् सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्ताम् रात्रिं युगसहस्रान्ताम् तेहो रात्रविदो जनाः ः अव्यक्ताद्व्यक्तयः सर्वाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्य रागमे प्रभवन्त्य रागमे रात्र्यागमे प्रलीयन्ते

भूत्वा भूत्वा प्रलीयते रात्र्यागमी वशः पार्थ रात्र्यागमी वशः पार्थ प्रभवत्यः रागमे प्रभवत्यः रागमे परस्तस्मात् भावोऽन्यः

यम् प्राप्य न निवर्तन्ते तद्धाम पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वनन्यया भक्त्या लभ्यस्त्वनन्यया

वृत्तिं चैव योगिनः आवृत्तिं चैव योगिनः प्रयातायान्ति कालम् कालम् वक्ष्यामि भरतर्षभ वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः अग्नेर् ज्योतिरह शुक्लः षण्मासा उत्तरायणम् षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति तत्र प्रयाता गच्छन्ति ब्रह्म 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 विदुचनाः धूमो रात्रिस्तथा कृष्णः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योतिः तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते योगी प्राप्य निवर्तते शुक्लकृष्णे गति ह्येते शुक्लकृष्णे गति हेते जगतः शाश्वते मते जगतः शाश्वते मते एकया वृत्तिम् एक अन्यया वर्तते पुनः अन्यया वर्तते पुनः नैते श्रुती पार्थ जानन् नैते श्रुति पार्थ ज्ञानन् योगी मुह्यति कश्चन योगी मुष्यति कश्चन तस्मात् सर्वेषु कालेषु तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन

सर्वमिदं विदित्वा अद्येति तत् विदित्वा योगी परं स्थानमुपैति चाद्यम् योगी परं स्थानमुपैति चाद्यम् ॐ तत्सत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे अक्षरपरब्रह्मयोगो नाम अक्षरपरब्रह्मयोगो नाम अष्टमोऽध्यायः अष्टमोऽध्यायः हरिः ओ हरिः ओ